ଜୟ ଜଗନ୍ନାଥ ସାଙ୍ଗମାନେ, ନମସ୍କାର। ପୁଣି ଗୋଟେ ନୂତନ ଫ୍ରେଶ୍ ବ୍ଲଗ୍କୁ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ। ଆଶା କରୁଛି ଆପଣମାନେ ଭଲରେ ଥିବେ। ଆଉ ଆଜି ଆମ ଘରେ ଭାଗବତ ଠାକୁରଙ୍କର ଜନ୍ମଦିନ ଆଜି। ଆଉ ଆଜି ଆମର ନନା ବି ଆସିବେ। ଆଉ ସେଠି କ'ଣ କେମିତି ହେଉଛି, ମୁଁ ଆପଣମାନଙ୍କୁ ଦେଖେଇବି। ଚାଲନ୍ତୁ ଯିବା, ଦେଖିବା। ସାଙ୍ଗମାନେ, ଏଠି କୁନୁ ତାଙ୍କର ସବୁ ନନା ଆସିବା ପୂର୍ବରୁ ସବୁ ପ୍ରସ୍ତୁତି କରିକି ସବୁ ସଜ କରି ରଖିଛନ୍ତି। ଆପଣମାନେ ଦେଖୁଥିବେ, ସବୁ ରେଡ଼ି ହେଇକି ଥୁଆ ହେଇଛି ଏଠି। ନନା ଆସିବେ, ଆରମ୍ଭ ହବ। ସାଙ୍ଗମାନେ, ବର୍ତ୍ତମାନ ନନା ଆସିକିରି ହୋମ ପାଇଁ ସବୁ ମୁର୍ଜ ପଡ଼ୁଛି। ସବୁ ସରଞ୍ଜାମ ତ ରେଡ଼ି ହେଇକି ରହିଛି। ନନା ତାଙ୍କର ବର୍ତ୍ତମାନ ରେଡ଼ି ସେ କଲେଣି, ବର୍ତ୍ତମାନ ପୂଜା ଆରମ୍ଭ କରିବେ। ତେଣୁ ହୋମ ଯେଉଁଟା ହେବ, ସେଇଟାକୁ ସେ ବର୍ତ୍ତମାନ ପ୍ରସ୍ତୁତି ଚଲେଇଛନ୍ତି। गायत्री गरुडो गदाधर गया जन्मन्धर गृहाणि च तानि सर्वाणि नश्यन्तु तदक्षिणं पदे पदे। माल्यपुष्पं वसरशीर्षते लक्ष्मी च पद्मं नभुरादिपाद्मपत्राणि रूपमयि शून्यघातम् इष्टनिशानमयीशान सर्वलोकमयीशान। धूपस्वाहा वनस्पतिरसदिव्या गन्धड्डासुमनो। ॐ भूर्भुवः भगवते सुखमुनये नमः। सुखमुनिमावायामि। सुखमुने प्रागतागत सुखमुने त्रागत यति तत्राधिष्ठानं कुर्वन् गुरां सुखमुनये आसनं नमः। सुखमुनये आसनफलासनं नमः। सुखमुनये पाद्यं नमः। अर्घ्यं स्वागं धूर् नमः। गन्धद्वारं द्वारसंयुतं गिरिशिनीं ईश्वरी सौरानं स्वामी। नैवेद्यं स्वाहा विज्ञानं वचनं दैव सारणमिदवगुन्धनं धेनुमुद्रामुदिगणं महामुद्रा परिग्रहाणि समुद्रां दर्शयति। श्रीधराभासं स्मराशैमधुराधरं धरं पीताम्बरपरीधानं सर्वाभरणभूषितं शीतपद्मासनं शान्तं विशारूढसुरोत्तमं चतुशतरुणासं च षडलोचनविराजितं रसनमणिसंज्ञाय सर्वकामार्थसिद्धये। ॐ अग्निदूतं दुरुहादेमविवाहं ओम वैष्णवनामाग्नये नमः। वैष्णवनामाग्नये वैष्णवनामाग्नये वैष्णवाग्नयासनं नमः। वैष्णवनामाग्नये आसनं नमः। वैष्णवनामाग्नये पादासनं नमः। वैष्णवनामाग्नये पाद्यं नमः। वैष्णवनामाग्नये पाद्यं नमः। अर्घ्यं स्वाहा। गन्धोर्नमः। माल्यभूषणं गन्धोर्नमः। माल्यभूषणं वसत्। ध्रुपदि वाजपति आचमनीयं सुराभिज्ञानं शैव स्थानं जवगुन्धनं धेनुमुद्रा औदिकण्ठमुद्राङ्गसेत्। ॐ अग्निदूतं गुरुराधे हगवाहोमसादयादिहग्नविष्णुपहनविद्यं स्व वैष्णवाने सुपहनविद्यं स्वाहा। प्राणाय समानाय स्वाहा। चन्द्रबलि नैवेद्यं स्वाहा। चन्द्रबलिपति आचमनीयं स्वाहा। मुखवासक्रं नमः। मुखवासपति आचमनीयं स्वाहा। ॐ स्वस्ति पुण्याः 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 एवं सुपरिमसुरां शान्ति भवतु। नागसभूतेन श्रीमता राजकिशोरवर्मनामया मम उभयदम्पत्योः उभय मम सपरिवारस्य द्विपादचतुष्पादसहितस्य सपुत्रकलस्य सर्वबाधाजीवविस्तारि नाम मात्रके যার সার সে জানে গতির বিচার। সুত সৌনক সম্বাদ সুখদেব পরীক্ষে ভেদ দ্বাদশ স্কন্ধে সমাপত জানাম শ্রী ভাগবত ত্রয়োদশ অধ্যায়ে পুনঃ দ্বাদশ হইলা সম্পূর্ণ 32 শত শত পদ দেশবাস প্রাকৃত বন্ধ বক্ষস্থলে কৌতুভম নাসাগ্রে গজমৌতিকಂ করতলে বেণুম করে কঙ্কনাম সর্বাঙ্গে হরিচন্দনম সুললিতম কণ্ঠে চ মুক্তাবলী গোপস্থে পরিবেষ্টিতো বিজয়তে গোপালচূড়ামণি গোপালচূড়ামণি। মন্ত্রহীनं ক্রিয়াহীनं ভক্তিহীनं সুরেশ্বর যৎপূজিतं ময়া দেব পরিপূর্ণं তদস্তু মে। রত্নাকর তব গৃহं গৃহিণী চ পদ্মা কিং দেয়মস্তি ভবতে পুরুষোত্তমায়। অধীরবামনয়না শ্রুতমানসায় দত্তং মনঃ যদুপতে ত্বমিদং গৃহাণ। শ্রী শ্রী ভগবতঃ বাসুদেবস্য চরণারবিন্দয়োः মর্দত ধ্যানপুষ্পং সমার্পয়ামি। ସାଙ୍ଗମାନେ, ଆମର ଏବେ ପୁଷ୍ପାଞ୍ଜଳି ଦିଆ ସରିଲା। ନମସ୍କାର। ମୋର। ଗୋବ୍ରାହ୍ମଣ ହିତାୟ ଚ ଜଗଦିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। ସାଙ୍ଗମାନେ, ଆମର ଭାଗବତ ଜନ୍ମରେ ଆମର ଚୁଡ଼ା ଘଷା ଆଉ ଶିରିଣୀ ଭୋଗ କରାଯାଇଛି, ଭୋଗ କରାଯାଇ ରଖାଯାଇଛି। ଆଶା କରୁଛି ଭିଡ଼ିଓଟି ଆପଣଙ୍କୁ ଭଲ ଲାଗିଥିବ। ଯଦି ଭିଡ଼ିଓଟି ଭଲ ଲାଗିଥାଏ, ତାହେଲେ ଲାଇକ୍ କରିବେ, ସେୟାର କରିବେ, ସବସ୍କ୍ରାଇବ୍ କରିବେ, କମେଣ୍ଟ ମଧ୍ୟ କରିବେ। ରହୁଛି, ଧନ୍ୟବାଦ।